पूज्य आचार्याः मार्गदर्शक दयानंद शर्मा महोदय च आदरणीय मुख्य अतिथे सुश्रुत जी आचार्य सह छात्राः मित्राणि च सर्वेभ्यः नमस्कारः। नमः सर्वेभ्यः। मम नाम रमा श्रीपति कोनेरु। मम MA टर्म प्रोजेक्ट कृते योगशास्त्रस्य विषयं चितवती अस्मि। श्रीकृष्णमाचार्य परम्परायां वर्षद्वयम् अधीतं मया किञ्चित्। तर्हि अत्र झटिति प्रार्थनया आरभामहे। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। आबाहुपुरुषाकारं शङ्खचक्रासिधारिणं सहस्रशिरसं श्वेतं प्रणमामि पतञ्जलिं। श्रीमते अनंताय नागराजाय नमो नमः। श्रीकृष्णवागीशयतीश्वराभ्यां सम्प्राप्त चक्राङ्कण भाष्यसारम् श्रीनूत्नरङ्गेन्द्र यतौ समर्पितस्वं श्रीकृष्णमार्यं गुरुवर्यमीडे विरोधे कार्तिके मासे सतताराकृतोदयम् योगाचार्यं कृष्णमार्यं गुरुवर्यमहं भजे। श्री गुरुभ्यो नमः। आदौ एकः प्रश्नः प्रष्टव्यः। योगो नाम कः इति भवतां मते? इदानीं समयाभावात् केवलं भवताम् उत्तराणि स्मरन्तु, यतः अग्रे पुनः पृच्छामि। निमेषं ददामि अधुना चिन्तयितुं स्मर्तुं च। अस्तु, तर्हि योगः षट्सु दर्शनेषु एकं दर्शनमस्ति। योगः एकः मार्गः अस्ति येन कैवल्यं प्राप्तुम् अवकाशः अस्ति इति। भगवद्गीतायाः स्वीकृताः अनेके श्लोकाः सन्ति यैः योग उच्यते। अत्र अस्यां प्रस्तुतौ वक्तुं विषयाः अधिकाः सन्ति, तर्हि समयाभावात् प्रस्तुतौ सर्वान् श्लोकान् न पठामि, किन्तु उपस्थापनस्य उपलब्धिः भवेत्येव इत्यस्मात् अग्रे द्रष्टुं शक्नुवन्ति। अपि च अग्रे सम्पूर्ण अन्तिमप्रस्तुत्यां विस्तृतया सर्वं वर्णितं भवति। इतोपि स्पष्टता इष्यते चेत् तदपि द्रष्टुं शक्नुवन्ति। अस्माकं गूगल् ड्रैव् मध्ये आरोपितं भवति अग्रे। तर्हि श्लोकाः सन्ति, किन्तु अधुना समत्वविषये वक्तुम् इच्छामि। समत्वम् इत्युक्ते भगवतः समीपस्थस्थितिः, मनसः अचञ्चलभावः, तस्मात् सूक्ष्मत्वं, मनसि शून्यता। यथा परब्रह्मन् अनेजत् अस्ति तस्य सामीप्यं, तत् शीतोष्ण सुखदुःखादि द्वन्द्वस्थितिषु समत्वम् एव योगः। किन्तु अद्यतनदिनेषु तु अद्यतनयोगः योगशास्त्रात् भ्रष्टः अस्ति। अनेके क्लेशाः सन्ति ये अग्रे प्रदर्श्यन्ते। तर्हि कथं क्लेशानां परिहारः इति अस्यां प्रस्तुतौ विवृते। अद्यतनयोगचिन्तने परिवर्तनानि अपेक्षितानि। तदर्थं योगशिक्षकानां कृते एकं प्रतिमानम् इव इयं प्रस्तुतिः, मॉड्यूल्, यया योगशास्त्रं प्रति तेषां प्रवृत्तिः प्रेरिता भवति इति मम चिन्तनम्। यतः न जानीमः यत् तैः शास्त्रम् अधीतं वा न वा। अद्यतनदिनेषु गुरुपरम्पराम् आश्रित्य योगपठनं न भवति, किन्तु योगशास्त्र अवगमनाय गुरुमुखादेव अध्ययनम् आवश्यकम्। तेन गुरुपरम्परायाः अपि आदरः भवति। अपि च योगशिक्षकाः तेषां पाठनद्वारा छात्रान् प्रति मूलस्य अपि च गुरुपरम्परायाः च आदरं सम्प्रदद्युः इति मम आशा। योगशास्त्रे यद्यद् उक्तमस्ति तस्य सर्वस्य अद्यतनदिनेषु पालनं कर्तुं क्लिष्टमेव, तत्तु अङ्गीकरोमि।
तादृशाः एव योगशास्त्रानुसारेण पालनं कर्तुं शक्नुवन्ति ये मोक्षं मनसि निधाय जीवन्ति। इदानीं तु अधिकतया जनानां कृते मोक्षः एव नापेक्षितः, अर्थकामौ एव मुख्यौ, धर्मचिन्तनमपि न्यूनातिन्यूनम्। तर्हि योगमार्गे न्यूनातिन्यूनं के विषयाः पालनीयाः योगत्वं प्राप्तुं? चित्तशुद्धये किं किं कर्तव्यम्? योगिवत् जीवितुं न शक्यते सर्वैरपि, किन्तु अद्यतन प्रसङ्गदृष्ट्या किञ्चित् परिवर्तनं कृत्वा आचरितुं शक्यते। सर्वेषां कृते यत् हितं भवति तत् करणीयम्। यथा कथञ्चित् योगः अनुसरणीयः एव। काले काले नियमाः परिवर्तिताः भवन्ति प्रसङ्गवशात्, तर्हि योगः सर्वथा न त्यक्तव्यः, किन्तु अद्यतन प्रसङ्गमनुसृत्य के धर्म अविरुद्ध परिष्काराः कर्तव्याः योगं पालयितुम् इति विचिन्त्य तदेव करणीयम्। यथा अत्र सुभाषितम् अस्ति, अनुगन्तुं सतां वर्त्म इति। इत्युक्ते यदि कृत्स्नं योगं न कर्तुं शक्यते तर्हि यान् भागान् कर्तुं शक्यते तानेव करोतु, सर्वथा कृत्वा मा तिष्ठतु इति तात्पर्यं। तावदेव अलम्। पूर्वजन्मसु योगः कृतः अस्माभिः सर्वैरपि, यतः पुरा एवमेव भवति स्म, सर्वे अपि योगम् आचरन्ति। किन्तु इह जन्मनः का स्थितिः, पूर्वतन योगसाधनस्य किम् अभवत् इति भगवद्गीतायाम् अपि अर्जुनः श्रीकृष्णं पृच्छति। तत्र अप्राप्य योगसंसिद्धिं कां गतिं कृष्णो गच्छति इति। तदा श्रीकृष्णः वदति, अनेके श्लोकाः सन्ति अत्र, किन्तु न वदामि। यः उत्तमकार्याणि आचरति तस्य दुर्गतिः कदापि न भवति इति। योगभ्रष्टः अपि शुचीनां श्रीमतां गेहे जन्म प्राप्नोति, उत धीमतां योगिनां कुले वा जायते। तत्र पूर्वजन्म योगवशात् पुनः योगपथि पतति इति तात्पर्यम्। इत्युक्ते कश्चिदपि योगः करणेन अपि फलं तु निश्चयेन लभ्यते, तर्हि धर्म अविरुद्ध परिष्कारान् कृत्वा योगः करणीयः एव। अग्रे पतञ्जलिना उपायाः अङ्गानि च उक्तानि, तानि अग्रे विवृणोमि। एवमेव करणीयम् इति नास्ति, किन्तु वैयक्तिकान् परिष्कारान् कृत्वा तान् प्रति प्रयत्नः तु भवेत्। उदाहरणार्थं ब्राह्मी मुहूर्ते उत्थाय अभ्यासः करणीयः इति चेत्, प्रायशः कार्यालये गतरात्रौ कार्ये मग्नः सन् विलम्बः जातः, तर्हि दिने अल्पभोजी भूत्वा यदा समयावकाशः लभ्यते तदा एव योगः करणीयः। किञ्चित् समायोजनं भवेत्, एवं करणेनापि फलं लभ्यते इति। तर्हि योगमार्गः केभ्यः इत्युक्ते, चतुर्विधं पुरुषार्थं ये मनसि निधाय जीवनम् आचरन्ति तेभ्यः योगः अत्यन्तं युक्तः भवति। अद्य योगो नाम केवलं शारीरिकव्यायामः, अर्थकामौ सम्यक् अर्जयितुं योगः सहकरोति इति तेषां चिन्तनं। यदि धर्मचिन्तनं मोक्षचिन्तनं न भवति तर्हि योगः भ्रष्टः। वस्तुतः शास्त्रीयचिन्तने मोक्षः मुख्यविषयः, अर्थकामौ गुणभूतौ। अद्य तु शास्त्रीयव्यवहारः नष्टः। योगशिक्षकाणामेव शास्त्रम् अनुसृत्य पाठाः भवेयुः, तदा एव शास्त्रम् उज्जीवितं भवति। इदानीं पाठकानां मनसि धर्ममोक्षविषयज्ञानं वर्धनीयम्। यत्र ते पठन्ति प्रमाणपत्रस्य कृते एव जनाः आगच्छन्ति। तर्हि किमर्थं योगः भ्रष्टः इत्युक्ते, आधुनिककाले क्षिप् व्यक्तं फलम् अपेक्षितम्। तस्मात् धर्मे मोक्षे च आसक्तिः न भवति, यतः किमपि व्यक्तरूपेण न दृश्यते। कार्यालये धनार्जने निमग्नः सन् योगाभ्यासार्थं समयावकाशः एव न भवति। अतः योग अवगमने वा जीवनपद्धतौ वा परिवर्तनानि अपेक्षितानि। योगशास्त्रस्य विषयः प्रसक्तिः च अत्र सन्ति। जीवात्म परमात्मनोः योगः यच्छास्त्रं ज्ञापयति तच्छास्त्रं योगशास्त्रम् इति योगतत्त्वोपनिषदि उक्तम्। शिवसंहितायां शिवेन साक्षात् उक्तं भवति, आलोक्य सर्वशास्त्राणि विचार्य च पुनः पुनः इदमेकं सुनिष्पन्नं योगशास्त्रं परं मतम् इति। यत् सर्वशास्त्रेषु परं योगशास्त्रम् इति तेन उक्तम्।
योगवसिष्ठे वसिष्ठः शिष्यं रामं प्रति वदति मनसः विषये द्वौ क्रमौ नाशाय योगो ज्ञानं च राघव योगो वृत्तिनिरोधो हि ज्ञानं सम्यक् अवेक्षणम् इत्युक्ते योगः वृत्तिनिरोधाय एंड ज्ञानं स्पष्टतया दर्शनार्थं ज्ञानम् असाध्य कस्यचिद् योगो ज्ञानं कस्यचिदेव च इत्युक्ते केषाञ्चन कृते योगः सुलभः भवति अन्येषां कृते ज्ञानं सुलभं भवति अतः मार्गद्वयं दत्तं तेन तर्हि अत्र अनुबन्ध चतुष्टयं वदामि चर्चयामः विषयस्तु मूलयोगशास्त्रचिन्तनं मूलग्रन्थानां पठनेन योगशास्त्रसिद्धान्तम् अवगम्य तदनन्तरमेव तस्य पाठनं वा नियोगः वा भवेत् इति नो चेत् अद्यतनयोगस्य स्थितिरिव भवति इति मत्वा मूलग्रन्थविषयाणां प्रस्तुतिः अस्ति अत्र प्रयोजनं तु अद्यतनयोगचिन्तने परिणामः एतस्याः प्रस्तुतेः उद्देशः शास्त्रगाम्भीर्यं प्रदर्शयितुं यथा योगचिन्तने परिवर्तनं प्रचोदयेत् तथा अधिकारी तु योगशिक्षकाः अपि योगशास्त्रस्य जिज्ञासवः एतस्मिन् वर्गे तु किञ्चिदिव शास्त्रपरिचयः यथा योगशिक्षकाणां मनसि विमर्शः भवेत् तथा रचितः सम्बन्धः तु प्रयोज्यप्रयोगः ज्ञेयः च अत्र आदौ एव वक्तव्यं भवति यत् अग्रे प्रस्तौ ये दोषाः उक्ताः मयापि अज्ञानेन कृताः स्युः कुर्वती अस्मि अपि अतः यदा तर्जन्या अन्यान् निर्दिशामि तदा अहमपि तेषु अन्तर्भावामि इति सम्यक् ज्ञात्वा आरभे अद्यतन काले योगः इत्युक्ते एका नव्यता फैशन् व्यायामस्य नूतना पद्धतिः किन्तु योगशास्त्रस्य उद्देशः कैवल्यमेव तर्हि अत्रैव विरोधः ज्ञायते तयोः अद्यतनयोगः अपि च योगशास्त्रं तयोः उद्देशे वा साधनेषु वा उपकारकेषु वा एकवाक्यता नास्ति तर्हि अस्यां प्रस्तुतौ भावना अस्ति किं भावयेत् इत्युक्ते योगचिन्तने परिवर्तनं भावयेत् केन भावयेत् मूलग्रन्थानां पठनेन अवगमनेन च भावयेत् कथं भावयेत् इत्युक्ते मूलसिद्धान्तस्य पुनः विनियोगेन भावयेत् तर्हि अर्वाचीनयोगचिन्तने साक्षात् के क्लेशाः सन्ति इति वक्तव्याः भवति अद्यतनदिनेषु योगः केवलं शारीरिकव्यायामः योगशिक्षकाः गुरुमुखात् न अधीयन्ते तेन सूक्ष्मरूपेण योगशास्त्रस्य अवगमनं न भवति अपि च प्रायशः सर्वत्र गुरुपरम्परायाः सर्वथा अनादरः ज्ञानस्य मूलं वा तस्य प्रभूतिः वा कुतः वा इति अनुक्त्वा योगः अपह्रियते अपि च अपात्राणां योगशास्त्रे प्रवेशः भवति केवलं धनार्जनाय योगशिक्षकाः भवेयुः सामान्यतया सर्वत्र प्रायशः आसनानामेव प्राधान्यं दीयते यद्यपि बहिरङ्गसाधनेषु सर्वापेक्षया प्राणायामः बलवत्तमः अस्ति तद् न भवति अपि च यमनियमानां पालनं न कुर्वन्त्येव तस्य विषये विमर्शं त्यजतु चिन्तनमपि न भवत्येव आहत्य 10 यमनियमाः ये अग्रे चर्चयामः तर्हि शरीर श्वास मनस योगेन एव ध्यानं शक्यं सिद्धताम् अकृत्वा ध्यानं प्रति प्रयत्नः भवति अपि च ध्यानस्थितौ मनः अधिकं भ्रमति चेत् तदा विमुखाः भूत्वा ध्यानप्रयत्नः त्यज्यते एवं न भवेत् डिसपायिण्ट् भूत्वा अपि च किमपि सङ्गीतं वा अन्यत् किमपि शृण्वन् योगाभ्यासः भवति अवधानम् अन्तः भवेत् बहिर्मुखं न यथा ललितासहस्रनाम्नि उक्तमस्ति अन्तर्मुखसमाराध्य बहिर्मुखसुदुर्लभा इति एवमेव अत्रापि प्रायः सर्वत्र भारतसंस्कृतौ बहिर्मुखसुदुर्लभ इत्युक्ते तत् प्राप्तुं कष्टं दुस्साध्यं योगाभ्यासे बहिर्मुखात् मनसः एकाग्र्यं न प्राप्यते एव तर्हि योगस्य को लाभः अपि च स्वस्य वस्त्रेषु वा स्वरूपेषु वा ध्या अधिका भवति अपि च जनाः परस्परं जल्पनाय मित्रैः मेलनाय च योगशालां प्रति गच्छन्ति
हठयोगप्रदीपिकायां प्रथमाध्याये षट्षष्ठे श्लोके उक्तमस्ति न वेषधारणं सिद्धेः कारणं न च तत्कथा क्रियैव कारणं सिद्धेः सत्यमेतन्न संशयः इति। इत्युक्ते सिद्धेः कारणं केवलं योगाभ्यासेन एव इति तात्पर्यम् अत्र सम्यक् युज्यते। अपि च अद्यतनयोगमते शरीरस्य द्वयोः पार्श्वयोः तुल्यता भवेत् इति कृत्वा शरीरं नियुङ्क्ते। तुल्यता भवेत् इति सत्यं, किन्तु नोदनेन न, केवलम् अवलोकनेन सहजतया तदेव व्यक्ता भवति। अस्माकं सर्वेषामपि दक्षिणवामभागयोः समानरीत्या आसनानि कर्तुं न शक्यते। एकस्मिन् पार्श्वे शरीरं शिथिलं भवति चेत् अन्यस्मिन् पार्श्वे किञ्चित् दृढं तस्यापेक्षया। अस्माकं संस्कारानुसारेण शरीरे अतुलिताः अंशाः सहजतया भवेयुः। अस्माकं कार्यं केवलं तेषाम् अवलोकनं कर्तव्यं। मम शरीरं ज्ञातुं भगवत अनुग्रहेण प्राप्तस्य मम शरीरस्य ममैव अङ्गीकारः भवेत् आदौ, किल? अतुलितानाम् अंशानाम् अङ्गीकारः अपि भवेत्। शरीरं नियुङ्क्ते चेत् आज्ञायाः निराकरणं भवति। एवं न भवेत्। केवलं शरीरस्य अवलोकनेन शनैः शनैः कालक्रमेण रोगः अपगच्छति, अपि च शरीरस्य स्वयमेव परिवर्तनं भवति। कथितुं न शक्यते इह जन्मनि वा अग्रिमेषु जन्मसु वा, किन्तु अभ्यासेन निश्चयेन प्राप्यते। अपि च अन्यान् दृष्ट्वा मयापि एवं करणीयम् इति मत्वा शरीरस्य शक्तिम् अतिक्रम्य अनादरः भवति। तस्मात् शरीरस्य एव हानिः। अपि च मम I have a problem with this. व्यवहारे संस्कृतपदानि न उपयुज्यन्ते इत्यस्मात् अर्थः लुप्तः भवति। अपि च भारतीयसंस्कृति मूलत्वं न ज्ञायते। कालक्रमेण तस्य विस्मृतिः भवेत्। पाश्चात्यदेशान् अनुसृत्य भारतदेशे अपि इयं स्थितिरेव प्रवृद्धा अस्ति अधुना। तर्हि सिद्धान्त अवगमनाय मूलग्रन्थाः के? प्रधानतया एतेषां क्लेशानां परिहारः योगशिक्षकाणां साक्षात् शास्त्रपठनं। तर्हि अस्यां प्रस्तुतौ आश्रितमूलग्रन्थाः येभ्यः शास्त्रज्ञानं स्वीकृतं प्रधानतया पतञ्जलियोगसूत्राणि, व्यासभाष्यं च, तस्य विवरणं, वार्तिकं, भगवद्गीता, यत्र अन्वयः अस्ति, यतः सम्पूर्णतया योगविषयमेव वदति इति कारणेन न प्रदर्शयामश्चेत् अन्यायं भवति। क्वचित् साङ्ख्यकारिका, सृष्टिविषयसम्बद्धविषयाः अत्र, हठयोगप्रदीपिका, अपि च श्रीकृष्णाचार्य गुरुपरम्परातः अधीताः केचन विषयाः। तर्हि अत्र योगशास्त्रपरिचयः संक्षेपेण। षट्सु दर्शनेषु अन्यतमं योगशास्त्रं। पतञ्जलिः मुनिः तस्य प्रवर्तकः। तस्य प्रागेव योगशास्त्रम् आसीत्, किन्तु पतञ्जलिना सम्यक् सूत्रव्यवस्था कृता। योगशास्त्रस्य विषये अष्टाधिक उपनिषत्सु 20 उपनिषदः योगसम्बद्धाः एव, यथा तेजो बिन्दु उपनिषत्, अमृत बिन्दु उपनिषत् इत्येवम्। एतस्मिन् दर्शने 3 प्रमाणानि अङ्गीकृतानि। प्रत्यक्ष अनुमान आगमाः प्रमाणानि इति सूत्रमेव अस्ति, प्रथमाध्याये 7मं सूत्रम्। ईश्वरस्य अङ्गीकारः अस्ति। ईश्वरप्रणिधानाद्वा इति 23तमे सूत्रादारभ्य 29पर्यन्तम् ईश्वरविषये एव सूत्राणि सन्ति। अपि च तेषां सत्त्वादः इत्युक्ते केवलं यद् अनुभूयते तस्यैव स्वीकारः, अन्यत् सद् वा असद्वा न वक्तुं शक्यते। अपि च चित्तस्य विषये अतिगभीरचिन्तनम् अस्ति योगशास्त्रे, यतः केवलत्वप्राप्तिपर्यन्तं चित्तमेव प्रधानकरणम्, अपि च प्रधान अवरोधः अपि तदेव भवति, चित्तम्। योगः वेदात् आगतः इत्यतः योगः एकः वेदविहितः यज्ञः अस्ति। यद्यपि अद्यतनदिनेषु यज्ञयागादिकान् कर्तुम् असमर्थाः वयं,
योगं वा पूजां वा कर्तुं शक्यते प्रतिदिनं। योगः न केवलम् अस्माकं हिताय किन्तु लोकहितायः अपि अस्ति इत्यस्मात् करणीयः। तर्हि योगसूत्राणि 4 अध्यायेषु स्थापितानि सन्ति। प्रथमाध्यायः समाधिपादः। अस्मिन् अध्याये योगो नाम कः, मनसः वृत्तयः, वृत्तिप्रशमने उपायाः, उपकारकाणि च, अभ्यासवैराग्ये, श्रद्धा, ईश्वर, यदा वृत्तयः क्षीयन्ते किं भवति, समाधिविषयाः च। तो चित्तं चतुर्विधं भवति: मूढं, विक्षिप्तं, क्षिप्तम्, ऐकाग्र्यं च। विक्षिप्तस्थितौ कदाचित् समस्थितिः शक्या, तस्यां समस्थितौ एव एकाग्रता साध्या, तदनन्तरमेव निरोधं प्रति प्रयत्नः शक्यः। तर्हि प्रथमाध्यायः प्रधानतया एकाग्रचित्ताय एव भवति। तत् प्राप्तुम् उपायाः अपि उक्ताः। निरुद्धचित्तं तु लक्ष्यमेव। अग्रिमाध्याय साधनपादः। अस्मिन् अध्याये क्रियाः उक्ताः। योगसाधनविषये क्रियायोगः कः, अविद्या का, किमर्थं भ्रमः, रागद्वेषौ, 8 अङ्गानि च। अङ्गेषु प्रत्याहारपर्यन्तं सूत्राणि। द्वितीयाध्यायः प्रधानतया मूढक्षिप्तचित्तयोः कृते अस्ति। अत्र विद्युत् गता। एनिवे, प्रधानतया अस्माभिः सदृशेभ्यः जनेभ्यः एतावदेव अलम् इत्युक्ते प्रथम-द्वितीयाध्यायौ। अस्यां प्रस्तुतौ प्रधानतया प्रथमा-द्वितीयाच्च स्वीकृतविषयाः एव। अग्रे किञ्चित् प्रगतस्तरः विभूतिपादः, कैवल्यपादः च। धारणायाः आरभ्य अवशिष्ट अङ्गानां सूत्राणि विभूतिपादे, अपि च योगमार्गे गच्छन् काः काः विभूतयः लभ्यन्ते ताः वर्णिताः सन्ति। कैवल्यपादे केवलपुरुषस्य चित्तविषयसूत्राणि। तर्हि योगदर्शने सृष्ट्यादिविषयाः संक्षेपेण चर्चयामः। सृष्ट्यादौ पुरुषः प्रकृतिः च वर्तते। अत्र योगदर्शने यदा तस्मिन् पुरुषे सृष्टा भवति तदा मूलप्रकृतिः सृष्टिकार्ये प्रवृत्त्यै प्रेरिता भवति। यतः अस्मिन् दर्शने पुरुषः निष्क्रियः, भोगाय अपवर्गाय च त्रिगुणात्मकं भोग्यप्रपञ्चं सर्वमपि सा एव सृजति। प्रकृतिः पुरुषस्य विकृतिः नास्ति। पुरुषः सर्वेषु द्रष्टा इत्युक्ते दृक्शक्तिः भूत्वा तेषां सर्वेषामपि अनुभवानां भोक्ता भवति। एतस्मादेव सहस्रशीर्षवदना, सहस्राक्षी, सहस्रपाद एतादृशानां नाम्नाम् अर्थान् अवगन्तुं शक्यते। वयमेव प्रकृत्या पुरुषाय सृष्टाः सहस्रशः अनुभवाः। वयमेव सहस्रशः एकमेकं शिरः, एकमेकं मुखं, चक्षुद्वयं, पादद्वयं सर्वेपि भगवतः अंशाः एव। अस्मद्वारा अस्माकम् अनुभवैः तस्य इच्छा पूर्यते। अस्माकं ये अनुभवाः तान् सर्वान् अपि पुरुषः अनुभोक्तुम् इच्छति। अग्रे साङ्ख्यकारिकायाः स्वीकृतं ज्ञेयः भवति यत् साङ्ख्ययोगौ पृथक् न स्तः। अत्र भगवद्गीतायाः श्लोकः चितः, साङ्ख्ययोगौ पृथक् बाला प्रवदन्ति न पण्डिताः इति। सारी, द्वयोः अपि सृष्ट्यादिविषयाः समानः एव। तर्हि साङ्ख्यकारिकातः स्वीकृताः केचन श्लोकाः अत्र उपयुक्ताः। तत्र मूलप्रकृत्या 7 प्रकृतिविकृतीनां सृष्टिः भवति इत्युक्ते अग्रिम चित्रेण किञ्चित् स्पष्टा भवति। इत्युक्ते महत्वा बुद्धिः वा इत्युक्ते समष्टिरूपेण महत् वा बुद्धि व्यष्टिशः व्यक्तौ बुद्धिः भवति। तत् सूक्ष्मातिसूक्ष्म पदार्थः, व्यक्तपदार्थः। सो तत्र बुद्धिः उत्पद्यते, अहङ्कारः उत्पद्यते, अपि 5 तन्मात्राणि यथा अत्र उक्तं 7 प्रकृतयः, 7 प्रकृतिविकृतयः 7। तदनन्तरं तेभ्यः मनः, 5 ज्ञानेन्द्रियाणि, कर्मेन्द्रियाणि, 5 भूतानि च आहत्य 16
विकाराः सृष्टाः भवन्ति। विकारेभ्यः पुनः अग्रे सृष्टिः न प्रचलति। अपि च ललितासहस्रनामसु एव उक्तं भवति, मूलप्रकृतिरव्यक्ता व्यक्ता व्यक्तस्वरूपिणी व्यापिनी विविधाकारा विद्या अविद्या स्वरूपिणी इति। इत्युक्ते सर्वेषु पदार्थेषु अव्यक्तादारभ्य व्यक्तपर्यन्तं विद्या अपि भवति, अविद्या अंशाः अपि भवन्ति। सा एव मूलप्रकृति सर्वत्र व्याप्य विविधाकारं प्राप्नोति इति तात्पर्यम्। इत्युक्ते सृष्टौ विद्यमानानां सर्वेषाम् अंशानां सूक्ष्मातिसूक्ष्मात् स्थूलपर्यन्तं सा एव प्रसवित्री। तर्हि महद् आद्य सूक्ष्मातिसूक्ष्म व्यक्तपदार्थः पुरुषः तु न तु प्रकृतिः अस्ति न विकृति एव। सा प्रकृतिः स्वयम् अचेतना सति पुरुषस्य चेतनाशक्त्या चेष्टायुक्ता भवति। चेतना एव सृष्टौ सर्वं सञ्जीवयति च। तर्हि योगदर्शने चित्तस्य क्लेशाः के इत्युक्ते अविद्या, अस्मिता, राग, द्वेष, अभिनिवेशाः क्लेशाः इति द्वितीयाध्याये तृतीयसूत्रम्। क्लेशाः दुःखं जनयन्ति। द्वितीयाध्याये पञ्चमं सूत्रं वदति अनित्य अशुचि दुःख अनात्मसु नित्य शुचि सुख आत्मख्यातिः अविद्या इति। इत्युक्ते नित्यानित्ययोः शुच्यशुच्ययोः सुखदुःखयोः आत्मानात्मनोः भ्रमः एव अविद्या। यथा यद् अनित्यम् अस्ति तद् नित्यम् इव भ्रान्तिः इत्येवम्। अविद्या चित्तस्य एकः क्लेशः। अविद्या अनादितः भवति किन्तु अनन्तः नास्ति, तद् अस्माकं वशे भवति। अग्रिमसूत्रं दृग्दर्शनशक्त्योः एकात्मता इव अस्मिता इति। अस्मिता अन्यः क्लेशः। वस्तुतः पुरुष सर्वेषु दृक्शक्ति इति उक्तं। बुद्धिः दर्शनशक्तिः भवति। तयोः भ्रमः एव अस्मिता। अहमेव अनुभोक्ता अस्मि इति चिन्तनं, यथा वयं चिन्तयामः सर्वेपि। अग्रिमसूत्रद्वयं सुखानुशयी रागः दुःखानुशयी द्वेषः इति। पूर्वम् अनुभूतं सुखं स्मरन् पुनः इच्छन् तत्प्रति अनुधावनं रागः। एवमेव दुःखानुशयी क्लेशः। किमपि उक्तम्? ओके। स्वरसवाही विदुषोऽपि समारूढः अभिनिवेशः इति। अभिनिवेश इत्युक्ते मरणजन्य भयजनक अविद्याविशेषः इति। इत्युक्ते मरणात् भीतिः। किन्तु मरणात् भीतिः कुतः आगता? यतः कदापि इह मरणं न अनुभूतम् अस्माभिः। तर्हि अत्र पूर्वजन्म निरूप्यते। पूर्वजन्म स्मृतिवशात् स्वभावेन भीः वहति। सर्वेषु भवति एवं, मूढेषु अपि भवति, महत्सु विद्वत्सु अपि एवमेव भवति इति सूत्रं वदति। एते दुःखजनकक्लेशाः। पदार्थः क्लेशवशात् उपरक्तः सन् पदार्थस्य मिथ्याज्ञानं भवति, दर्शनं सम्यक् न भवति। अपि च पदार्थग्रहणे अपि दोषाः भवेयुः, यथा अतिदूरम् अतिसामीप्यम् इत्येवं सन्ति किल। इति कारणेन एव योगमार्गः उक्तः चित्तस्य क्लेशनिवारणाय। तर्हि योगमार्गः कः इत्युक्ते यदा मलिनम् उपनेत्रं भवति तदा तद्वारा स्पष्टतया द्रष्टुं न शक्यते। तद्वत् भवति अस्माकं क्लेशपूरितचित्तम्। अस्माकं दृश्यं सम्यक् न दृश्यते। योगमार्गे एतन् मलिनं निष्कास्यते। यथा दर्शनं सम्यक् भवेत् तथा अपि च द्रष्टारं द्रष्टुं शक्यते, न तु कल्पितं दृश्यम्। तर्हि सुलभः नास्ति योगमार्गः। अतिदुस्तरः, भयङ्करे अरण्ये सञ्चार इव, विस्तृते समुद्रे तरणमिव। यतः एतत् प्रयाणम् एकाकिना एव शक्यम्। एतस्मिन् पथि यद्यपि मार्गदर्शकः गुरु भवति, एकाकिना एव गन्तव्यम्। अत्र भगवद्गीतायाः श्लोकाः चिताः उद्धरेत् आत्मानम् इति। इत्युक्ते वयमेव स्वयम् उद्धारणं वा निपातनं वा कुर्मः। आत्मनः मित्रं वा वैरी वा वयमेव, मार्गे कोऽपि अन्य नास्ति इति तात्पर्यम्।
अपि च यततोऽपि कौन्तेय इन्द्रियाणि प्रमाथीनि इति। यद्यपि विवेकिनः गाढप्रयत्नः भवति तथापि इन्द्रियाणि बलात् मनः अपहरन्ति। तर्हि कियान् प्रयत्नः आवश्यकः अस्माभिः चिन्तयन्तु। तदर्थं पतञ्जलिना चित्तप्रसादनार्थं समाधिपादे उपायाः उक्ताः, अपि च साधनपादे साधनानि उक्तानि। तेषां साहाय्येन योगमार्गे शनैः शनैः सर्तुं प्रभवाम। तर्हि मूलग्रन्थावन अवगमनम्। योगसूत्रेषु आदौ एव लक्ष्यम् उक्तं। प्रथमे अध्याये प्रथमे सूत्रे मङ्गलम् उक्त्वा अथ योगानुशासनम् इति उक्त्वा द्वितीयादारभ्य सूत्रत्रयस्य विवरणम् अधुना। योगश्चित्तवृत्तिनिरोधः इति द्वितीयम्। योगशब्दस्य अनेके अर्थाः भवेयुः, किन्तु अत्र योग इत्युक्ते चित्तवृत्तिनिरोधः इति। चित्तं सहजतया त्रिगुणात्मकं भवति, तस्मिन् प्रवृत्तिस्थितिशीलत्वम् अस्ति, सदा चञ्चलं भवति, मूढविक्षिप्त क्षिप्त स्थितिषु सदा भ्रमद् भवति, यथा घट्याः निदोलवत् पेण्ड्युलं वत् इतस्ततः। विक्षिप्तस्थितौ कदाचित् समस्थितिः शक्या, तस्मात् एकाग्रतायाः प्रसक्तिः, अपि च तस्मात् अनन्तरं निरुद्धस्थितिः च। एताः मूढविक्षिप्तक्षिप्तस्थितयः अनिवार्यः, किन्तु तासां निवारणप्रयत्नः एव योगः। भगवद्गीतायां किञ्चित् भिन्नरीत्या उक्तः, किन्तु समान एव। तत्र सत्वं निर्मलत्वात् इति, रजो रागात्मकं विद्धिः, तमस्तु अज्ञानजं विद्धिः इति। तर्हि तृतीयसूत्रं वदति तदा द्रष्टुः स्वरूपे अवस्थानम् इत्युक्ते यदा वृत्तयः शामयन्ति तदा चित्तं निजस्वरूपे सुप्रतिष्ठा भवति इति। वृत्तिसारूप्यम् इतरत्र अग्रिमसूत्रम् इत्युक्ते यावत् पर्यन्तं निरोधः न प्राप्यते तावत् पर्यन्तं वृत्तयः पीडयन्ति। वृत्तिभिः पीडितं रागद्वेषयुक्तं मम मनः सदा दुःखम् अनुभवति इत्युक्ते योगः करणीयः एव, नो चेत् एवमेव भवति एवं स्थितिः। अग्रे पञ्चवृत्तयः काः इति उक्ताः प्रथमाध्याये षष्ठे सूत्रे। प्रमाण विपर्यय विकल्प निद्रा स्मृतयः इति। प्रमाण इत्युक्ते प्रमाज्ञानं, विपर्ययः मिथ्याज्ञानं, विकल्पः इत्युक्ते वस्तुनः अभावात् अपि यदा कल्पनां कुर्मः तदा विकल्पः। निद्रा स्मृति तु स्पष्टे एव। सर्वत्र योगलक्ष्ये प्रधानतया चित्तशुद्धिविषये एव उल्लिखितम् अस्ति। शरीरस्य दृढता आरोग्यं च अपि मनसि एव। अनारोग्यं बलहीनता वा मनसि कर्षणवत् उद्वेगवत् वा प्रादुर्भवति। तर्हि द्वादशसूत्रं चित्तवृत्तिनिरोधः कथं साध्यम् इति वदति। तस्मै कानि उपकारकाणि इति। अभ्यासवैराग्याभ्यां तन्निरोधः इति। द्वयोः अभ्यासस्य अपि च वैराग्यस्य प्रामुख्यता उक्ता। भाष्यं वदति चित्तनदी कल्याणाय वहति किन्तु पापाय अपि वहति। तर्हि अभ्यासेन विवेकस्रोतसः दार्ढ्यं भवति, वैराग्येन अविवेकस्रोतसः विच्छित्तिः इत्युक्ते नाशः भवति। तर्हि अभ्यासः कः, तस्य लक्षणानि कानि? अग्रे सूत्रं वदति तत्र स्थितौ यत्नोऽभ्यासः इत्युक्ते स्थितिसम्पादनार्थं यत् साधनम् अनुष्ठीयते तद् अभ्यासः। अग्रिमसूत्रं वदति अभ्यासलक्षणानि। स तु दीर्घकालनैरन्तर्य सत्कार आदरा आसेवितो दृढभूमिः। योगसूत्रेषु वस्तुतः आदरशब्दः नास्ति, किन्तु अस्माकं गुरुः श्रीकृष्णाचार्यवर्येण योजितः। अस्मिन् सूत्रे आसेवितः इति प्रत्येकतया उक्तं। पौनःपुन्येन सम्यक् सेवितः इत्यर्थः। यत् साधनं सम्यक्तया पौनःपुन्येन दीर्घकालं यावत् नैरन्तर्यरूपेण स्वस्य कृते सेवारूपेण इत्युक्ते आदरेण च अनुष्ठीयते स एव अभ्यासः भवति, न तु अन्यत्। तर्हि वैराग्यं किम्?
दृष्टानुश्रविकविषयवितृष्णस्य वशीकारसंज्ञा वैराग्यम् इति। दृष्टविषयः अपि आनुश्राविकविषयः च तान् प्रति रागः न भवेत्। दृष्टविषयः यथा स्त्रियः ऐश्वर्यम् अन्नपानादिकम्, आनुश्राविक इत्युक्ते आगमिकविषयाः यथा स्वर्गादिः। वैराग्यम् इत्युक्ते केवलं वितृष्णत्वं न, अत्र चत्वारः स्तराः उक्ताः शङ्करभगवत्पादविवरणे। अन्तिमस्तरः भवति दृढवैराग्यं, वशीकारसंज्ञा वैराग्यम्। तर्हि भगवद्गीतायामपि दुर्निग्रहस्य मनसः विषये उक्तं भवति, अभ्यासेन तु कौन्तेय वैराग्येण तु गृह्यते इति। अग्रे क्रियायोगविषये वदामि। विशेषतया अत्र वक्तव्यं भवति, यतः अभ्यासेन सम्बन्धः अस्ति इति कारणेन द्वितीयाध्याये प्रथमसूत्रं तपस्वाध्यायेश्वरप्रणिधानानि क्रियायोगः इति। अत्र यः तपस्वी नास्ति योगः न सिद्ध्यति इति उक्तम्। तपसा एव क्लेशबीजानि दग्धानि भवन्ति, तेन चित्तप्रशमनं भवति, समाधिं प्रति प्रयत्नः सफलं भवितुम् अर्हति। क्रियायोगस्य द्वितीयांशः स्वाध्यायः इत्युक्ते मन्त्राणां जपः, यथा प्रणवमन्त्रः, अपि च शास्त्र अध्ययनं वा स्वाध्यायः। ईश्वरप्रणिधानम् इत्युक्ते सर्वकार्याणाम् ईश्वरार्पणम्। अत्र द्वितीयसूत्रं क्रियायोगस्य प्रयोजनं वदति। समाधिभावनार्थः क्लेशतनुकरणार्थश्च क्रियायोगेन समाधिं भावयेत् इति। अपि च क्लेशानां कृषीकरणम् अपि प्रयोजनं। श्रीकृष्णाचार्य वदति स्म, यथा तक्षकः काष्ठं कालक्रमेण पुनः पुनः एकमेकं संस्तरणं तक्षयति, अपि च काष्ठं श्लक्ष्णीकरोति, तथा पुनः पुनः दैनन्दिन अभ्यासेन क्लेशतनुकरणं भवेत् इति। तर्हि योगमार्गे श्रद्धा अत्यन्तम् आवश्यकी। 20तमे सूत्रे श्रद्धा वीर्य स्मृति समाधि प्रज्ञा पूर्वक इतरेषाम् इति। अत्र इतर इत्युक्ते देवेभ्यः वा विदेहिभ्यः वा इतराः इत्युक्ते अस्माभिः सदृशाः सामान्यजनाः। अस्माकं कृते दृढश्रद्धा आवश्यकी। एकं श्रद्धासूक्तं स्मरामि अत्र। श्रद्धयाग्निः समिध्यते इति। तस्मिन् श्रद्धायाः वैशिष्ट्यं प्रशंसा च अस्ति। श्रद्धा इत्युक्ते दृढविश्वासः। यत्र कुत्रापि श्रद्धा अस्ति चेत् मार्गे अग्रे गन्तुम् अग्निना प्रेरितः इव भवति। श्रद्धया अग्निः समिध्यते इति। क्षन्तव्यम्। तैत्तिरीयब्राह्मणे अस्ति एतत्। सा श्रद्धा माता इव योगिनम् अशुभेभ्यः रक्षति इति व्यासभाष्ये उक्तम्। श्रद्धया योग साधनानुष्ठानं प्रति वीर्यम् इत्युक्ते उत्साहः उत्पद्यते। वीर्येण आगमज्ञानादि विषयाणां दृढतरा स्मृतिः भवति। एवं स्मृत्या प्रशान्तचित्तं भवति। एवं समाहितचित्तस्य बुद्धेः शुद्धता अपि च स्पष्ट अवगमनं भवतः। तेन तद् यथार्थवस्तु ज्ञायते सुलभतया। एतत् सर्वं श्रद्धायुक्त अभ्यासादेव साध्यम्। तर्हि अग्रिमसूत्रं भवति तीव्रसंवेगानाम् आसन्नः इति। अपि च 22तमे सूत्रे मृदु मध्य अधिमात्रत्वात् ततोऽपि विशेषः इति। इत्युक्ते एते द्वे सूत्रे वदतः यत् अस्माकं श्रद्धा यावत् तीव्रा अस्ति तावत् शीघ्रं फलमाप्यते इति। मृदुमध्य अधिमात्रभेदात् श्रद्धा भवेत् मनुष्येषु। भगवद्गीतायाम् अपि श्रद्धाविषये उक्तं। श्रद्धावान् भजते यो मां समे युक्ततमो मतः। युक्ततमः इत्युक्ते उत्तमयोगी। यः श्रद्धावान् अस्ति स एव उत्तमयोगी इति। अपि च अश्रद्धायाः निन्दारूपेण अश्रद्धया हुतं दत्तं तपस्तत्त्वं कृतं च यत् इति। श्रद्धां विना कस्यापि कार्यस्य फलं न भवति इत्युक्तम्। अपि च तत् कार्यम् असद् भवति।
तर्हि एतावत् कथनानन्तरं दृढाभ्यासः भवेत्, वैराग्यं प्रति उत्सुकः प्रयत्नः भवेत्, तीव्र अधिमात्र श्रद्धा भवेत् इत्येवं। किन्तु केषाञ्चन व्यक्तीनां मनः अतीव चञ्चलं भवति। पूर्वोक्त उपायाः अभ्यास वैराग्यं श्रद्धा च यद्यपि प्रयोजकाः, तथापि अन्ये मार्गाः सन्ति किम्? तदर्थं पतञ्जलिमुनिना करुणया चित्तप्रशमनार्थम् उपायाः दत्ताः। तेषु आदौ सुलभतमः उपायः ईश्वर ईश्वरप्रणिधानाद्वा इति। ईश्वरे भक्त्या मनः निधाय ईश्वरे मनःप्रणिधानं करणेन एव फलप्राप्तिः भवति इति, अनायासेन अनुगृह्णाति इति। भगवद्गीतायामपि अनेके श्लोकाः सन्ति ईश्वरार्पणविषये। अनन्याश्चिन्तयन्तो मा यत् करोषि यदश्नासि तत् कुरुषु मदर्पणम् इति, मयि सर्वाणि कर्माणि सर्वधर्मान् परित्यज्य, अनेक प्रकार श्लोकाः सन्ति भगवद्गीतायां यत्र शरणागतिविषये उक्तं भवति। आहत्य ईश्वरप्रणिधानेन अस्माकं कार्यं सुलभं भवति, यतः एते स्मारयन्ति यत् इह मम कर्तृत्वं किमपि नास्ति इति। मुख्यविषयः वक्तव्यः। एकं सूत्रं वदति ईश्वरप्रणिधानेन अभ्यासे अन्तरायाः ये इत्युक्ते अभ्यासे ये अवरोधाः शक्याः ते अपगच्छन्ति इति। 9 अन्तरायाः उक्ताः। व्याधि स्त्यान संशय प्रमाद आलस्य अविरति भ्रांति दर्शन अलब्ध भूमिकत्व अनवस्थितत्वानि इति 9 अन्तरायाः। ईश्वरप्रणिधानेन एतेषाम् अभावः इति उक्तः। तर्हि उपायान्तराणि प्रच्छर्दन विदारणाभ्यां वा प्राणस्य इति। इत्युक्ते प्रच्छर्दन इत्युक्ते एक्सलेशन्, विधारण इत्युक्ते रिटेन्शन्, इत्युक्ते कौष्ठ्यस्य वायोः इत्युक्ते नाभेः आरभ्य नासिकाभ्यां निर्गमनं प्रच्छर्दनम् उच्छ्वासः। विधारणम् इत्युक्ते श्वासस्य स्तम्भवृत्तिः। एवं करणेन चित्तप्रशमनं लभ्यते। अग्रिम उपायः विषयवती वा प्रवृत्तिरुत्पन्ना मनसः स्थिति निबन्धिनी इति। पंच इन्द्रियः विषयाः यथा शब्दस्पर्शरूपरसगन्धाः। उदाहरणार्थं नासिकाग्रं यदा यत्र गन्धस्य उपलब्धिः भवति तस्मिन् स्थाने यदि योगी धारणां करोति तर्हि सा प्रवृत्तिः चित्तं स्थितौ निबध्नाति इति, संशयं निवारयति। तेन श्रद्धायाः दृढं भवति, अपि च समाधिप्रज्ञायै द्वारं भवति इति। एवमेव अन्येषु विषयेषु अन्येषु विषय उपलब्धिस्थानेषु। अग्रिम उपायः विशोका वा ज्योतिष्मति इति। यदा हृदयकमले धारणा भवति तदा बुद्धेः किञ्चित् ज्ञानं भवति, अपि च बुद्धिसत्त्वं प्रकाशते इति। भगवद्गीतायां ईश्वरः सर्वभूतानां हृद्देशे अर्जुन तिष्ठति इति इत्यस्मात् हृद्देशे धारणा ज्योतिष्मति प्रवृत्तिः। उपायान्तरं वीतरागविषयं वा चित्तम् इति। यस्मात् रागः निर्गतः स वीतरागः। यथा ऋषीणां चित्तं तान् अवलम्ब्य धारणा भवति चेत्, इत्युक्ते तेषां प्रवर्तनविषये वा विमर्शः भवेत्, रोल् माडल् एव। तैः ऋषिभिः उपरक्तः सन् चित्तं तदाकारं प्राप्नोति, चित्तस्य स्थैर्यं प्राप्तुं योग्यता भवति इति। इतोपि अन्यः उपायः दत्तः स्वप्ननिद्राज्ञानालम्बनं वा। निद्रायां वृत्तयः निपातिताः भवन्ति तमसा। एतदेव विषयं यत् निद्रा वृत्तिशून्या भवति इति, एतदेव अवलम्ब्य चित्तं तदाकारं प्राप्नोति इति। स्वप्ने तु विषयशून्यता एव भवति, इत्युक्ते इन्द्रियाणां न बाध्यते, इन्द्रियाणि न बाध्यन्ते। यदा स्वप्नं प्रचलति तदा किन्तु ज्ञानं तु भवत्येव। समटैम्स् ऐडियास् स्फुरन्ति स्वप्नेषु कदाचित्। अन्य उपायः यथाभिमतध्यानाद्वा इति। यस्मिन् विषये अत्यन्तम् आसक्तिः अस्ति तं ध्यायेत् उत भगवतः मूर्तिं ध्यायेत्। एवं दत्तानाम् उपायानां साहाय्येन चित्तप्रशमनं भवति।
तदा किं भवति चित्तप्रशमने? चित्तप्रशान्तता तां प्राप्य अनन्तरं स्थितिः कथं भवेत् इति सूत्रद्वयेन। इत्युक्ते चित्तं सूत्र चित्तं सूक्ष्मातिसूक्ष्म परमाणुमपि ग्रहीतुं शक्नोति, अपि च महत्वमपि ग्रहीतुं समर्थः भवति इति। अग्रिमसूत्रं वदति क्षीणवृत्तेः इति। चित्तस्य वृत्तयः क्षीयन्ते, तदा स्फटिकमणिः यदा वस्तुनः समीपे स्थाप्यते तदा वस्तुना उपरक्तः सन् तदाकारं प्राप्नोति किल, तद्वत् चित्तमपि एवमेव भवति। तेन वस्तुनः ज्ञानं स्पष्टतया अभिगम्यते। तर्हि चित्तप्रसादनार्थम् युक्तयः अपि दत्ताः। युक्तयः प्रतिदिनं सेवनीयाः, कल्टिवेट् करणीयाः। 23तमे सूत्रे अत्युत्तमा युक्तिः अस्ति, मैत्री करुणा मुदितोपेक्षाणां सुख दुःख पुण्यविषयाणां भावनातः चित्तप्रसादनम् इति। षड्वैरि परिहारार्थम् एव अस्ति एतत् सूत्रं तु। ललितासहस्रनामसु अपि एतस्य सूत्रस्य उल्लेखः अस्ति, मैत्र्यादिवासना लभ्या इति नाम्नि। इत्युक्ते तां शक्तिं प्राप्तुं वा मूलप्रकृतिं ज्ञातुं वा सुलभः उपायः मैत्र्यादिवासनसम्पादनद्वारा इति। अत्र सूत्रस्य उद्देशः, सर्वप्राणिषु यदा सुखं दृश्यते तदा मैत्रीं भावयेत्, तया असूयादिभावनाः वर्जिताः भवन्ति। यदा दुःखं दृश्यते तदा करुणां भावयेत्, यदा पुण्यकार्याणि दृश्यन्ते तदा मुदितं भावयेत्, अपि च अपुण्यकार्याणि दृश्यन्ते चेत् तदा उपेक्षा करणीया, इत्युक्ते उदासीनता भवेत्। तस्मात् मनसि व्याकुलता न भवति, एकाग्रचित्तं सम्पद्यते इति। अग्रिमा युक्तिः, यमनियमानां विरोधः अनुभूयते कदाचित्, तदर्थं पतञ्जलिना अन्या युक्तिः दत्ता। द्वितीयाध्याये 33तमे सूत्रे वितर्कबाधने प्रतिपक्षभावनम् इति। यमनियमानां विरुद्धानि आलोचनानि बाधन्ते चेत् तेषां प्रतिपक्षं भावयेत्। इत्युक्ते एवं नियमेभ्यः विपरीतरीत्या करणेन किं भवति, असत्यवचनेन वा हिंसाकरणेन वा इत्येवं करणेन वा किं भविष्यति इति दीर्घविमर्शः भवेत्। तदा अधोगतिविषये विचिन्त्य विरुद्धचिन्तनं त्यक्तव्यम् इति। अग्रिमसूत्रे इतोपि विस्तृततया प्रतिपक्षभावनविषये वर्णितः। वितर्काः हिंसादयः कृतकारिता अनुमोदिता लोभ क्रोध मोहपूर्वकाः मृदु मध्य अधिमात्राः दुःख अज्ञान अनन्तफलाः इति प्रतिपक्षभावनम्। नियमविरुद्धानि कार्याणि कृतानि वा भवन्तु, कारितानि वा भवन्तु, अनुमोदितानि वा भवन्तु, समानफलमेव भवति इति। तानि पुनः त्रिधा, लोभेन वा क्रोधेन वा मोहेन वा, तानि पुनः त्रिधा, मृदु इत्युक्ते मृदु मध्य आदिमात्र लोभः, मृदु मध्य आदिमात्र क्रोध इत्येवं तेषां दुःखम् अज्ञानम् अनन्तफलम् अस्ति इति प्रतिपक्षभावनम् इति एवं चिन्तनं भवेत् इति। तेभ्यः विपाकः भवति, यस्य दुष्प्रभावः अग्रे मयि निश्चयेन भवति, तर्हि विपाकम् अनिष्टं भावयन् वितर्कान् प्रति निग्रहः अभ्यस्तव्यः। एवं भवेत् प्रतिपक्षभावनम्। तर्हि क्लेशतनुकरणार्थम् अभ्यासः कथं भवेत् इत्युक्ते पतञ्जलिना योगमार्गं प्रति प्रवृत्त्यै साधनानि दत्तानि, तानि योगाङ्गानि इत्युच्यन्ते। द्वितीय अध्याये 28तमे सूत्रे योगाङ्गानुष्ठानात् अशुद्धिक्षये ज्ञानदीप्तिः आविवेकख्यातेः इति स्पष्टं। योगाङ्गानुष्ठानात् चित्तस्य वृत्तयः शाम्यन्ते, विवेकस्रोतः अविच्छिन्नरूपेण वहति, अशुद्धिक्षयः भवति, अपि च ज्ञानं प्रकाशते। एतदर्थम् अङ्गानि एतस्मिन् सूत्रे अग्रिमसूत्रे उल्लिखितानि सन्ति। यम नियम आसन प्राणायाम प्रत्याहार धारणा ध्यान समाधयः अष्टौ अङ्गानि इति। तर्हि यमाः के? अहिंसा सत्य अस्तेय ब्रह्मचर्य अपरिग्रहाः यमाः।
इत्युक्ते कथं यमानां पालनम् इत्युक्ते पुनः पुनः यमस्य आदरः भवति चेत् तस्मिन् यमे प्रतिष्ठा भवति। यथा पुनः पुनः सत्यमेव चितं चेत् सत्यप्रतिष्ठा भवति। इत्युक्ते सत्यस्य अभ्यासः, असत्यात् निग्रहः च। यमानां भङ्गेन मनसः कालुष्यं भवति, यमानां पालनेन सिद्धयः लभ्यन्ते। केवलं योगमार्गे कुत्र अस्मि इति निर्धारणार्थमेव सिद्धयः, न तु उपयोगाय। यमनियमाः सिद्ध्यर्थं न पाल्यन्ते, अन्तःकरणशुद्ध्यै एव पाल्यन्ते। मा विस्मरन्तु यत् योगशास्त्रे ये विषयाः उक्ताः ते सर्वेपि कैवल्यमुद्दिश्य एव सूचिताः सन्ति, न तु सिद्धयः सङ्ग्रहणार्थं। सिद्धयः गुणभूताः। योगे केवलत्वं प्रधानं। शरीरशक्तिः वा दृढता वा एवमादयः अपि कैवल्यसिद्धये एव, न तु सौन्दर्याय वा कालक्षेपाय वा। एते एवमेव नियमाः। शौच, सन्तोष, तपः, स्वाध्याय, ईश्वरप्रणिधानानि नियमाः इति। नियमाः तु स्वसाधनपति सः कुर्वन्ति। नियमैः अपि सिद्धयः प्राप्यन्ते, किन्तु समयन्यूनात् तत्र न उच्यते। अग्रिमम् अङ्गं, तृतीयम् अङ्गं आसनं, स्थिरसुखमासनम् इति। आसने उपविष्टे तदा स्थैर्यं भवेत्, सुखमपि भवेत्। इत्युक्ते आसने यदि शरीरदृढता भवति तर्हि श्वासस्य गतेः परिवर्तनं न भवति, आयासः न भवति। प्रयत्नशैथिल्य अनन्तसमापत्तिभ्याम्, आसने प्रयत्नः भवेत्। प्रयत्नेन शरीरं कम्पते, किन्तु तद्वारा एव अभ्यासेन नैव शरीरदृढता प्राप्यते। चित्तम् आसनं प्राप्नोति इति, आसने दृढं भवति इति तात्पर्यम्। ततो द्वन्द्वानभिघातः, आसनजयात् शीतोष्ण द्वन्द्वैः न बाध्यते इति। शीतोष्णादि द्वन्द्वैः न बाध्यते, एवं सामर्थ्यमस्ति आसनानां। श्रीकृष्णमाचार्य वदति स्म यत् श्रीमहाविष्णोः शय्या आदिशेषः तस्य शिरसि भूमिमपि धरति। गरुडः तस्य शाश्वतवैरी अस्ति, तत्रैव तिष्ठति। तथापि भयवर्जितस्य आदिशेषस्य शरीरे स्थैर्यमस्ति, यथा भूदेवी न बाध्यते, अपि च मार्दवमपि अस्ति। यथा श्रीमहाविष्णोः शयने सुखं भवति, एवं भवेत् स्थितिः आसनेषु इत्युच्यते स्म तेन। भवद्भिः ज्ञातं किल यत् पतञ्जलिमुनिः आदिशेषस्य अवतारः इत्युच्यते इति। तर्हि प्राणायामः बहिरङ्गसाधनेषु बलवत्तमः अस्ति। द्वितीयाध्याये प्राणायामम् उद्दिश्य 5 सूत्राणि सन्ति, किन्तु आदौ प्राणायामः किमर्थम् इति वक्तव्यं भवति। योगवसिष्ठे वसिष्ठः शिष्यं रामं प्रति वदति यत् परब्रह्मण मनः प्राणः च शरीरस्य कार्याय दत्तौ। प्राणहीनं परिस्पन्दं त्यक्त्वा तिष्ठति मूकवत्, इत्युक्ते विना प्राणं शरीरं जडपदार्थः, गन्तुं वा कार्यं कर्तुं न शक्नोति। मनसः स्पन्दनं प्राणः, प्राणस्य स्पन्दनं मनः, इत्युक्ते मनः चलति चेत् यदा मनः चलति तदा प्राणः चलति, यदा प्राणः चलति तदा मनः अपि चलति। एतौ विहरतौ नित्यम् अन्योन्यं रथसारथि, इत्युक्ते तयोः सम्बन्धः, रथश्च सारथिश्च तयोः सम्बन्धः एव भवति। प्राणस्पन्दनजये यत्नः कर्तव्य धीमकोच्चकैः, इत्युक्ते धीमन्तः प्राणस्य नियमनं कर्तुं प्रयत्नः कुर्वन्ति इति प्राणायामस्य प्रशस्तिः। एवं मनसः च प्राणस्य च सम्बन्धं ज्ञात्वा प्राणायामेन मनसः नियमनं पतञ्जलिना एकेन अङ्गरूपेण एव एकं साधनं दत्तम्। तर्हि सूत्राणि तस्मिन् सति श्वासप्रश्वासयोः गतिविच्छेदः प्राणायामः इति लक्षणमुक्तम्। तस्मिन् सति इत्युक्ते आसनजयः भूत्वा तदनन्तरं श्वासोच्छ्वासस्य अनियतगतेः विच्छेदः एव प्राणायामः। श्वासः दीर्घः सूक्ष्मः च भवेत् इति उक्तम्। 255 सूत्रे ततः क्षीयते प्रकाशावरणम्, इत्युक्ते
प्राणायामः एकम् उत्कृष्टं तपः, येन अन्तःकरणशुद्धिर्भवति, अपि च तेन पुनः ज्ञानं प्रकाशते इति। अग्रिमसूत्रं धारणासु च योग्यता मनसः इति। धारणासु मनसः सामर्थ्यं सम्भवति प्राणायामेन इति। धारणा विषये अग्रे उच्यते। भगवद्गीतायामपि एकः अपाने जुह्वति प्राणं प्राणे पानं प्राणं प्राणे पानं तथा परे इति अस्ति। एतदपि निरूपयति यत् प्राणायामः अपि एक वेदविहितयज्ञः। यतः अर्जुनं प्रति यज्ञविषयः कथनसमये एव एष श्लोकः उक्तः। अन्यप्रसङ्गे यागप्रसङ्गे वेदे एकम् अर्थवादवाक्यम् उक्तं भवति, वायुर्वै क्षेपिष्ठा देवता इति। इत्युक्ते वायुः शीघ्रगामी। तर्हि वायु देवताकयागकरणेन क्षिप्रं फलं लभ्यते इति। तद् अत्रापि योजयितुं शक्यते। आयुर्वेदशास्त्रात् स्वीकृत्य अपि प्राणायामस्य प्राधान्यम् इतोपि अवगम्यते। उत्साहोच्छ्वास निश्वास चेष्टा वेगा प्रवर्तनैः सम्यक् गत्या च धातूनाम् अक्षाणां पाटवेन च इति। एतेन ज्ञायते यत् शरीरे सर्वाः चेष्टाः अपि शरीरे स्थितस्य वायोः एव कार्याणि। तर्हि शरीरे वायवंशः बाध्यते चेत् झटिति रोगपीडिताः भवेम इति आयुर्वेदे सम्यक् ज्ञायते। वायुः शीघ्रगामी, तदुपरि सर्वासां चेष्टानां नियमनं वातेन एव भवति इत्यतः। एवमेव रोगाः सन्ति चेत् वायुनियमनेन झटिति स्वास्थ्यं वर्धते। यतः केवलं वायुः न, किन्तु प्राणान् वहति इत्यतः। प्राणायामेन प्राणाः यत्र शरीरे गन्तव्याः तत्र गच्छन्ति, तत्र वहन्ति च। अन्यः एकः विषयः, विष्णु सहस्रनामसु एकं नाम अस्ति, वायुवाहन इति अस्ति। वायुः वाहनं यस्य सः वायुवाहन। तर्हि साक्षात् श्री महाविष्णुः अस्मासु श्वासद्वारा सञ्चरति, सञ्जीवयति च। चित्ते क्लेशवशात् एष सूक्ष्मविषयः अस्माभिः नावगम्यते, नानुभूयते, किन्तु भगवान् अस्मासु सर्वत्र व्याप्तः अस्ति इति निश्चयम्। तर्हि कथम् एतस्य अनुभवः इत्युक्ते प्राणायामः एकप्रकारः अस्ति। तर्हि आसनस्तरे प्राणायामस्तरे यमनियमानां पालनं द्वये वा किमपि समापनीयं भवति। समयः जायमानमस्ति। अस्तु अस्तु, तर्हि किञ्चित् अग्रे सरयित्वा 5 निमेषेषु समापयति। अस्तु। प्रत्याहारेण इन्द्रियाणि चित्तं प्रति आगच्छन्ति। अपि च भगवद्गीतायाः श्लोकः धारणा, देशबन्धः चित्तस्य धारणा इत्युक्ते पुनः धारणाविषये यदा यदा पुनः पुनः मनः स्वीकृत्य पुनः एकस्थाने एव, एकस्मिन् स्थाने एव स्थापयामः, तद् धारणा भवति। ध्यानं तु प्रगतस्तरः ध्यानं तु दीर्घकालधारणायाः अभ्यासेन ध्यानं भवति। तस्मिन्नेव देशे तिष्ठति, पुनः पुनः तत्र आनेतुम् आवश्यकता न भवति, तत्रैव तिष्ठति इति ध्यानं। किन्तु तेजोबिन्दुपनिषदि ध्यानस्य विषये बहु कष्टम् इति उक्तं। दुस्साध्यं च दुराराध्यं च दुष्प्रेक्षं च दुराश्रयं दुर्लक्ष्यं दुस्तरं ध्यानं मुनीनां च मनीषिणाम् इति। तेषामेव दुस्साध्यम् अस्ति चेत् तर्हि अस्माकं का स्थितिः इति। एतावत् सुदीर्घम् आलोचनम् अस्ति योगशास्त्रे। कियद् अद्भुतं शास्त्रम् अस्माकं योगशास्त्रं, किन्तु पवित्रस्य योगस्य अत्यल्पं गौणम् अंशं स्वीकृत्य अद्य $125 बिलियन् केवलम् एकः व्यापारः कृतः। तर्हि चिन्तयन्तु, योगचिन्तने परिवर्तनानि अस्माकं कृते एव अत्यन्तम् उपयोगकरं भवन्ति किल। तर्हि एतैः प्रश्नैः प्रस्तुतिं समापयामि। अधुना प्रस्तुतेः अनन्तरं पुनः पृच्छामि, योगो नाम कः इति। भवद्भिः यत् क्रियते तद् शास्त्रानुसारेण अस्ति किम्?
एण्ड् अपि च एतया प्रस्तुत्या योगशास्त्रं ज्ञातुं भवन्तः प्रेरिताः सन्ति किम् इति। आम्, तर्हि तेन प्रस्तुतिः समाप्ता। क्षन्तव्यं यत् वक्तव्याः अधिकाः विषयाः सन्ति इत्यस्मात् झटिति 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 उक्ताः। किन्तु मम अन्तिम प्रेजेण्टेशन् अपि कृपया पश्यन्तु। तस्मिन् तु तस्यां तु विस्तृततया बहु बहु सुन्दरम् अस्ति एतत् शास्त्रं प्रदर्शितं विस्तृतया अत्र। धन्यवादः। धन्यवादः रमा भगिनी, अतीव प्रेरणात्मका आसीत् भवत्याः प्रस्तुतिः। तत्र सम्पूर्णस्य योगदर्शनस्य स्वरूपनिरूपणं यदस्ति तद् बहु सम्यक् भवती प्रतिपादितवती। अपि च आर्वाचीनपद्धत्याम् इदानीं यत् योगशास्त्रस्य अध्ययनं वा अभ्यासः वा क्रियते तत्र समस्याः सन्ति, कथं परिहर्तव्याः इत्यपि सम्यक् प्रतिपादितवती। अन्येषां केषाञ्चन प्रश्नाः सन्ति चेत् प्रष्टुं शक्नुवन्ति। अनन्तरं शुश्रुतवर्याः नमस्ते। बहु सम्यक् आसीत् भवत्याः प्रस्तुतिः। अनेके नूतनविषयाः मया अद्यैव ज्ञाताः। धन्यवादाः। अत्र भवत्या अपात्राणाम् अत्र पात्रं वर्तते योगाभ्यासे इति यत् उक्तं तद् मयापि अनुभूतं। बहु सम्यक्। इतोपि योगाभ्यासे अस्माकं शास्त्रं पठित्वा करणीयम् इति प्रेरिता अस्मि। बहु धन्यवादः। बहु सम्यक् आसीत् रमाजी। धन्यवादः महोदय। अन्ये किमपि प्रष्टुं वा वक्तुं वा इच्छन्ति? तर्हि अहम् इदानीं शुश्रुतमहोदयं आह्वयामि, किञ्चित् तेषां वचोभिः प्रेरयितुम् एकं फीड्बैक् अपि तत्र दीयताम् इति। नमः सर्वेभ्यः। सम्यगेव रमाजी तया उपस्थापितं योगविषये। किञ्चित् वक्तव्यम्, अर्थात् सा यां परम्परां सम्यक् अभ्यस्य आचरति प्रतिदिनं योगं, सा तु विष्णुपर्यन्तं गच्छति इति कृत्वा तन्मध्ये कृष्णमाचार्याणां यावदपि ज्ञानं प्राप्तं तदनुसारेण सा वदति। अतः तद् परम्परानुसारम् इत्येव सङ्गृह्य उक्तं तया। अतः स एकः विषयः। द्वितीयः, तत्र साङ्ख्ययोगो पृथक् बालाः प्रवदन्ति न पण्डिताः इति भगवद्गीतायां यदुक्तं तत्र साङ्ख्यं नाम ज्ञानम् इत्यर्थः, परं साङ्ख्ययोगः नाम कर्म इति। साङ्ख्ययोगो पृथक् बालाः प्रवदन्ति न पण्डिताः इति साक्षात् तस्य सम्बन्धः अत्र साक्षात् कर्तुं न शक्यते। अर्थात् अग्रे सप्तमे अध्याये अष्टमे च यदुच्यते भिन्ना प्रकृतिरष्टधा इति, तत्र प्रायेण तयोः सम्बन्धः स्यात् साङ्ख्यस्य भगवद्गीतायाः। अत्र साङ्ख्ययोगो पृथक् बालः इति कर्मणः ज्ञानस्य विषये च पृथक् उक्तम् इति मया अधीतं बहु कालात् पूर्वम्। अतः तदेव तदपि श्रुतं मया, किन्तु साङ्ख्ये च योगे च समानविषयाः इति वक्तुं प्रायः अन्यः श्लोकः चितः भवति, चेतव्यः भवति। अयं श्लोकः सर्वथा न लगते तस्मिन् अवसरे। अतः साङ्ख्ययोगो इति कर्मणः ज्ञानस्य विषये उक्तम्। तदेकं। पुनः सत्कारः सेवितः दृढभूमिः इति। तत्र आचार्याणां कृष्णमाचार्याणाम् एकं
शब्दाधिक्यं यद् योजितम् आदरेण इति प्रायशः आचार्यमतानुसारम् इति स्वीकृत्य तत्तु स्वीकर्तव्यम्। अन्यथा सूत्रेषु तन्न वर्तते, परम् आचार्याणाम् इयं मतिः इति यदुक्तं तत् सम्यगेव। यथा भिमतति पुनः मया किञ्चित् कुत्रचित् स्लैड्स् मध्ये पूर्वमपि न स्वीकृतम्, अर्थात् न स्वीकृतं नाम मया न उल्लिखितं कुत्रचित्। पुनः अहं पश्यामि, यदि भवद्भिः प्रेष्यते अहं दृष्ट्वा फीड्बैक् दत्सामि। इदानीं विशिष्य धर्म अर्थ काम मोक्ष इति चतुर्विधपुरुषार्थेषु तत्र किम् अधिकारिणाम् अयोग्यत्वादिति यः अंशः उक्तः, प्रायशः केषाञ्चित् केवलं वित्तचित्तानां तथा अयम् अभिप्रायः, अन्यथा अर्थः अपि पुरुषार्थेषु एकः इति कृत्वा कदाचित् सर्वथा दोषाय इति कर्तुं न शक्यते, परम् अर्थः अपि एकः पुरुषार्थः। आधुनिके क्षेत्रे यदि अर्थः एव योगस्य कारणं, योगस्य प्रेरकः इति चेत् तत्र कश्चन क्लेशः। अन्यथा यदि उपबृंहणार्थं यथा कैवल्यार्थम् अर्थः अपि यदि उपबृंहते तर्हि तत्र दोषाय न स्यात् इति मम अभिप्रायः विशिष्य। परम् एकस्मिन् स्लैड् मध्ये सत् इति किमपि उक्तं, तद् सद् इति स्यात् यदि सन्धेः प्रयोगः भवति तर्हि सद् इति स्यात्। पुनः कुत्रचित् शब्दानां विभागः संयोगः कुत्रचित् सम्यक् कर्तव्यः, अन्यथा विषयस्पष्टता आसीत्। यावदपेक्षितं तावदुक्तम्। अस्माकं शास्त्रेषु किम् एकं वाक्यमस्ति, संक्षेपविस्तराभ्यां निष्प्रपञ्चः प्रपञ्च्यते इति। यः कश्चित् विषयः संक्षेपेण विस्तरेण च तस्य अवगमः ज्ञानं भवति इति कृत्वा भवत्या आदौ संक्षेपेण कृतं परं विस्तरेण च उक्तं, प्रायशः विस्तरेण वक्तुं समयावकाशः न स्यात् कदाचित् इति कृत्वा भवत्या किञ्चित् शीघ्रमेव समापितम्, अन्यथा सम्यगेव आसीत् भवत्याः प्रस्तुतिः। एतावत् वक्तव्यमासीत्। पुनः साङ्ख्यस्य योगस्य उभयोः अपि एकवाक्यता अस्ति, परं कदाचित् एकवाक्यता नाम एकमेव तत् एकमेव शास्त्रं द्विधा उक्तं। तत्र पुनः वेदान्तस्य च कुत्र संयोगः कुत्र तेषां संवादः समन्वयः यत्र यत्र स्यादिति दृष्ट्वा किञ्चित् वक्तव्यं भवति। अन्यथा द्वैत द्वैतविभागः अद्वैतविभागः इति कृत्वा अन्यथैव गृह्णन्ति। परम् एतेषां सर्वेषामपि दर्शनानां पुनः शास्त्रान्तराणामपि उद्देश्यम् एकमेव स्यात्, तद् मोक्षप्राप्तिः इति। पारम्पर्येण साक्षात् वा मोक्षप्राप्तिरेव अन्तिमं लक्ष्यं स्यात्। अतः केन मार्गेण कस्मिन् स्तरे कस्मिन् विभागे च प्रतिदर्शनम् उपकरोति तत् लक्ष्यप्राप्तये इति एकं मॉडेल् कृत्वा, यथा अस्माकं गैड् एण्ड् फिलासफर् अस्ति साई महोदय, सः सर्वदापि मॉडेल् विषये बद्धादरः, सः कथयन् भवति सर्वेष्वपि विषयेषु मॉडेल् यदि क्रियते तर्हि किं शास्त्रं कुत्र उपकरोति, तस्य स्थानं तस्य सामर्थ्यं तस्य असामर्थ्यं वा यद्यस्ति तत्सर्वं ज्ञात्वा अग्रे नेतव्यं स्यात्। अतः सम्यक् उक्तं, सम्यक् श्रुतं, सम्यक् प्रस्तुतं, सम्यक् गृहीतम् इति कृत्वा सुष्ठु वचनं एतावत् समयं दत्तेभ्यः सर्वेभ्यः अपि मम
नमस्काराः समर्प्यन्ते। धन्यवादः। धन्यवादः। धन्यवादः।